चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवधात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुको दण्ड पद्ममालालसत्करा दृष्टा त्वां मुमुहुर्देवाः प्रणे तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवाह उवाच जयलक्ष्मी जगन्मातः जयलक्ष्मीपरात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय शान्ते जय श्रीलिते रमे जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्जपादपङ्कजशोभिते अणोरणुतरे लक्ष्मिमहतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता हृदयम्भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम् दृशश्चन्द्रार्कदहनादिशः कर्णा भुजः सुराः मरुतस्तु

వారిని మన గ్రామాన్ని భక్తులందరినీ కూడా పరిపూర్ణంగా ఎటువంటి కష్టాలు నష్టాలు లేకుండా ఎటువంటి పట్టాముల విద్యా లేకుండా ఒక సంతోషాలతో ఉండాలని కోరుకుంటూ మనస్ఫూర్తిగా చంద్రజీ చంద్రచక్ర స్వామి అందరికీ లభిపోతే అట్లాగే నన్ను కూడా మీరు కనిపెట్టుకుంటూ ఉండాలని మరి మరి కోరుకుంటూ జై శ్రీమ